तादृश परस्पर सम्मेलनेन प्रीतिः अभिवृद्धा भवति, सर्वत्र शान्तिः भवति। भारतं समग्र जगति शान्ति प्रतिपादकम् एकैकं राष्ट्रं भारतम्। अन्ये राष्ट्राः युद्धकारिणः केवलं भारतमेकं युद्धं स्वयं युद्धं न कृतवान्। अस्मिन् जगति अमेरिका देशः प्रतिवर्षं युद्धं करोति, ब्रिटन् देशः युद्धं करोति, अन्ये देशाः युद्धं कुर्वन्ति। केवलं भारतं स्वयं युद्धं न करोति। यदि अन्यः युद्धं करोति तदानीम् उत्तरं ददाति, न तु स्वयं युद्धं करोति। भारतस्य इतिहासे कदापि स्वयं युद्धं न कृतम्। अतः समग्र लोके भारतमेव एकैकं राष्ट्रं शान्ति प्रतिपादकं राष्ट्रम्। वस्तुतः भारते विभिन्न जनाः सन्ति। अन्य देशेषु एतादृश प्रभेदः नास्ति। भारतदेशे प्रति 10 किलोमीटर् मध्ये भाषा चेंज भवति, भाषा व्यत्यासः भवति, आहार व्यत्यासः भवति, सर्वं व्यत्यस्तं भवति। परन्तु सर्वे अपि वयं शान्तिप्रियाः, अतः युद्धं न भवति। अतः मूलगुणः शान्तिगुणः, प्रीतिगुणः भारतस्य गुणः। तादृशगुणस्य संरक्षणं कर्तव्यं। स्वार्थीजनैः युद्धप्रेरणा कर्तुम् अवकाशः न दातव्यः। तादृश अवकाश निराकरणार्थं शान्ति सम्मेलनं, सौहार्द सम्मेलनम् अत्यन्तम् आवश्यकं वर्तते। भारतस्य सन्देशः पञ्चमुखी आञ्जनेय सन्देशः। आञ्जनेयस्य मुखानि 5, परन्तु हृदयम् एकम्, हृदयं 5 न। एवं भारतस्य मुखानि, मुस्लिं मुखानि, हिंदू मुखं, क्रिश्चियन् मुखम्, अनेक मुखानि सन्ति, परन्तु भारतस्य हृदयम् एकमेव। हृदये सर्वदा प्रीतिः भवति। तादृश हृदय सम्मेलनं, हृदय ऐक्यम् अत्यन्तम् आवश्यकम्। तादृश सम्मेलनम् इदानीं मङ्गलापुरी नगरे प्रचलति इति मङ्गलकरं, लोकमङ्गलं, लोककल्याणं भवति इति वयम् अत्यन्तं सन्तोषं प्रदर्शयामः। तदपि कृष्णमूर्तिद्वारा भवति, पोलीस् द्वारा। पोलीस् जनाः फैरिंग मध्ये प्रसिद्धाः, न तु एतादृशकर्मणि। परन्तु वस्तुतः पोलीस् जनाः यदि एतादृशकार्यं, संघटनकार्यं, सौहार्दसम्मेलनं कुर्वन्ति, फैरिंग आवश्यकता नास्ति, तत्र लाठीचार्ज् आवश्यकता न भवति। अतः आदर्श पोलीस् जनः कृष्णमूर्ति इति वयं भावयामः। एतादृश कार्ययोजनेन सर्वेषां पोलीस् जनानाम्, आरक्षकजनानां मार्गदर्शनं कृतवान् इति वयम् अभिनन्दनं कृत्वा सर्वेषां शुभं भवतु, शान्तिः भवतु इति सम्प्रार्थनां कृत्वा वयं विरमामः।